नमः। हरिः ओम्। नमः आव्याधिनीभ्यः नमः आव्याधिनीभ्यः नमः आव्याधिनीभ्यः विविध्यन्तीभ्यश्च वो नमः विविध्यन्तीभ्यश्च वो नमः विविध्यन्तीभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः नमः उगणाभ्यः नमः उगणाभ्यः नमः उगणाभ्यः त्रिगुंहतीभ्यश्च वो नमः त्रिगुंहतीभ्यश्च वो नमः त्रिगुंहतीभ्यश्च वो नमः नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमः नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमः नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमः नमो गृत्सेभ्यः नमो गृत्सेभ्यः नमो गृत्सेभ्यः गृत्सपतिभ्यश्च वो नमः गृत्सपतिभ्यश्च वो नमः गृत्सपतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः नमो व्रातेभ्यः नमो व्रातेभ्यः नमो व्रातेभ्यः व्रातपतिभ्यश्च वो नमः व्रातपतिभ्यश्च वो नमः व्रातपतिभ्यश्च वो नमः नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो गणेभ्यः नमो गणेभ्यः नमो गणेभ्यः गणपतिभ्यश्च वो नमः गणपतिभ्यश्च वो नमः गणपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो विरूपेभ्यः नमो विरूपेभ्यः नमो विरूपेभ्यः विश्वरूपेभ्यश्च वो नमः विश्वरूपेभ्यश्च वो नमः विश्वरूपेभ्यश्च वो नमः नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमो महद्भ्यः नमो महद्भ्यः नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः क्षुल्लकेभ्यश्च वो नमः क्षुल्लकेभ्यश्च वो नमः नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः नमो रथिभ्यः नमो रथिभ्यः नमो रथिभ्यः अरथेभ्यश्च वो नमः अरथेभ्यश्च वो नमः अरथेभ्यश्च वो नमः नमो रथिभ्यो रथेभ्यश्च वो नमः नमो रथिभ्यो रथेभ्यश्च वो नमः नमो रथिभ्यो रथेभ्यश्च वो नमः नमो रथेभ्यः नमो रथेभ्यः नमो रथेभ्यः रथपतिभ्यश्च वो नमः रथपतिभ्यश्च वो नमः रथपतिभ्यश्च वो नमः नमो रथेभ्यो रथपतिभ्यश्च
रथपतिभ्यश्च वो नमः नमो रथेभ्यो रथपतिभ्यश्च वो नमः नमो रथेभ्यो रथपतिभ्यश्च वो नमः नमः सेनाभ्यः नमः सेनाभ्यः नमः सेनाभ्यः सेनानिभ्यश्च वो नमः सेनानिभ्यश्च वो नमः सेनानिभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमः नमः शत्रुभ्यः नमः शत्रुभ्यः नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः सङ्ग्रहीतृभ्यश्च वो नमः सङ्ग्रहीतृभ्यश्च वो नमः नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः नमस्तक्षभ्यः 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 रथकारेभ्यश्च वो नमः रथकारेभ्यश्च वो नमः रथकारेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः नमः कुलालेभ्यः नमः कुलालेभ्यः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः कर्मारेभ्यश्च वो नमः कर्मारेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमः पुञ्जिष्टेभ्यः नमः पुञ्जिष्टेभ्यः नमः पुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमः निषादेभ्यश्च वो नमः निषादेभ्यश्च वो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः नमः इषुकृद्भ्यः नमः इषुकृद्भ्यः नमः इषुकृद्भ्यः धन्वकृद्भ्यश्च वो नमः धन्वकृद्भ्यश्च वो नमः धन्वकृद्भ्यश्च वो नमः नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः नमो मृगयुभ्यः नमो मृगयुभ्यः नमो मृगयुभ्यः श्वनिभ्यश्च वो नमः श्वनिभ्यश्च वो नमः श्वनिभ्यश्च वो नमः नमो मृगयुभ्यः श्वनिभ्यश्च वो नमः नमो मृगयुभ्यः श्वनिभ्यश्च वो नमः नमो मृगयुभ्यः श्वनिभ्यश्च वो नमः नमः श्वभ्यः नमः श्वभ्यः नमः श्वभ्यः श्वपतिभ्यश्च वो नमः श्वपतिभ्यश्च वो नमः श्वपतिभ्यश्च वो नमः नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रगंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रात
गणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः।